इदं मैत्री संस्कृत संस्कृति प्रतिष्ठानं सम्प्रति वार्ताः श्रूयन्तां प्रवाचिका पूर्णिमा मुत्नाळ्। सर्वकारः विकसित भारतस्य निर्माणार्थम् आधुनिक आधारभूत संरचनासु अभूतपूर्वनिवेशं करोति इति प्रधानमन्त्रिणा नरेन्द्र मोदिना प्रतिपादितम्। ह्यः अपराह्ने तावत् गौतम बुद्ध नगर जनपदस्य जेवर क्षेत्रे नोएडा अन्ताराष्ट्रिय विमानपट्टनस्य प्रथम चरणीयोद्घाटनं विधाय श्रीमोदिना निगदितं यत् विगत एकादश वर्षेषु आधारभूत संरचनायाः आयव्ययकं षड्गुणाधिकं प्रवर्धितम्। रेलवे विद्युतीकरणस्य विषये प्रधानमन्त्रिणा सूचितं यत् 14,200 वर्षात् पूर्वं 20,000 किलोमीटर परिमितम् आसीत्। तत् अधुना 40,000 किलोमीटर मिताधिकं सञ्जातम्। साम्प्रतं प्रायः 100% ब्रॉडगेज सञ्चालस्य विद्युतीकरणं पूर्णम् अभवत्। श्री मोदिना प्रोक्तं यत् पश्चिम एशिया क्षेत्रे विगत मासतः प्रवृत्त युद्धेन बहवः देशाः खाद्य पदार्थानां तैलस्य वातेन्धनस्य उर्वरकाणाम् अभावं सम्मुखीकुर्वन्ति। श्री मोदिना प्रतिपादितं यत् यद्यपि विश्वस्य प्रत्येकोऽपि देशः अनेन सङ्कटेन सह युध्यते तथापि भारतं स्वनागरिकाणां सामर्थ्येन पूर्णशक्त्या अस्य सङ्कटस्य प्रतिकारार्थं सज्जो वर्तते। ह्यः प्रातः विशाखापट्टनं देहलीं प्रति आगच्छतः इंडिगो विमानस्य आपत्कालीन अवतरणं देहल्याः इंदिरा गांधी अंतर्राष्ट्रीय विमानस्थानके कारितम्। यतोहि एकस्मिन् प्रभागे शंका उत्पन्ना। अस्मिन् विमाने 61 प्रवासिनः आसन्। नागरिक विमानन मन्त्रालयानुसारं प्रातः पादोन 11 वादने विमानयाने पूर्ण आपातकालः घोषितः। देहली अग्निशमन सेवया प्रोदीरितं यत् सूचना अवाप्य तत्र अग्निशमन वाहनानि तत्कालं प्रेषितानि आसन्, किन्तु विमानस्य कापि क्षतिः नैव अभवत्। सर्वे प्रवासिनः च सुरक्षिताः सन्ति। नेपालस्य पूर्व प्रधानमन्त्री केपी शर्मा ओली ह्यः गतवर्षस्य जेएनजी आन्दोलनस्य दमनविषये निगृहीतः। अवधेयं यत् बालेन्द्र शाहस्य जेएनजी आन्दोलनस्य निरीक्षण आयोगस्य प्रतिवेदनानन्तरं निगडनम् अभवत्। पश्चिम एशिया क्षेत्रे युद्धस्य स्थितिः अतीव गभीरा वर्तते। उपत्यका क्षेत्रस्य अनेकेषु भागेषु नूतन प्रक्षेपास्त्र आक्रमणानि ड्रोन आक्रमणानि च अभवन्। एतानि आक्रमणानि तावत् रक्षा प्रणालिभिः मध्ये एव विफलीकृतानि। लेबनान देशे हिजबुल्लाह केन्द्रेषु इस्राएल देशेन पुनः आक्रमणं विहितम्। अधिकारिभिः विज्ञापितं यत् बैरूतः दक्षिणी लेबनान क्षेत्रयोः अनेके जनाः हताहताः अभवन्। मुर्शिदाबादस्य रघुनाथगंज स्थले प्रवृत्ता हिंसायां निगृहीतानाम् उपद्रवीणां संख्या इदानीं 30 अभवत्। अस्यां हिंसायां तावत् एकस्याः धार्मिक संस्थायाः 2 प्रमुखापि सम्मिलितौ स्तः। प्रधानमंत्री वरिष्ठ भाजपा नेता च नरेंद्र मोदी अस्य मासस्य 30 दिनांके नमो तंत्रांशेन मेरा बूथ सबसे मजबूत संवाद कार्यक्रमे आसाम पुदुचेरी राज्ययोः कार्यकर्तॄन् सम्बोधयिष्यति। सामाजिक अन्तर्जालीय पटलस्य एकस्मिन् सन्देशे मोदी न्यगदीत् यत् विगत दशके आसाम राज्यस्य प्रगतिः सर्वेषां पुरतः स्पष्टा अस्ति। राज्यं च सर्वक्षेत्रेषु विकासपथि अस्ति। तेन अवलोकितं यत् निरन्तर विकासकार्याणां कारणात् जनाः पुनः 5 वर्षाणां कृते डबल इंजन एनडीए प्रशासनं चेतुं सज्जाः सन्ति। अद्य प्रातः 11 वादने प्रधानमंत्री नरेंद्र मोदी आकाशवाण्या मन की बात इति कार्यक्रमावधौ स्वीयं मनोगतं देशस्य विदेशस्य च जनैः समं विनिमयीकरिष्यति। अयं हि अस्य लोकप्रिय कार्यक्रमस्य 32+100तमो भागो भविष्यति। अस्य प्रसारणम् आकाशवाण्याः दूरदर्शनस्य च सर्वेषु केन्द्रेषु AIR न्यूज अन्तर्जालपुटे तथैव न्यूज ऑन AIR दूरभाषा तन्त्रांशे भविष्यति। भारतीय जनता पार्टी इति
वरिष्ठ नेता केंद्रीय गृहमन्त्री अमित शाहः ह्यः पश्चिमबङ्गे ममता बेनर्जी इत्यस्याः नेतृत्वयुतस्य तृणमूल कांग्रेस सर्वकारस्य उपरि सुरक्षायाम् अनवधानस्य सहैव राज्यस्य आर्थिक दुर्दशायाः गम्भीरम् आरोपं प्रक्षिप्तवान्। केन्द्रीय वाणिज्योद्योग मन्त्री पीयूष गोयलः अब्रवीत् यत् विश्व व्यापार संघटने उरुग्वे चक्रा इत्यावधौ निर्मितानां विसङ्गतीनां निवारणं चर्चायाः मुख्यविषयो भवेत्। तेन प्रतिपादितं यत् सर्वेभ्यः सदस्यदेशेभ्यः उत्पादनक्षमता वृद्ध्यै, वृत्तिः सृजनाय तथा वैश्विक व्यापारे सहभागितायै समानाः अवसराः भवेयुः इति। ह्यः सायं बेंगलुरु नगरे इंडियन प्रीमियर लीग स्पर्धायाः ऊनविंशतितमस्य संस्करणस्य शुभारम्भो अभवत्। उद्घाटन क्रीडायां गतवर्षस्य विजेता रॉयल चैलेंजर्स बेंगलुरु दलं यं चिन्नस्वामी क्रीडाङ्गणे सनराइजर्स हैदराबाद दलेन सह क्रीडित्वा विजयं सम्प्राप्तवान् इति वार्ताः। धन्यवादाः।